अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 52 सर्गः। तस्य तद्वचनं श्रुत्वा वानरस्य महात्मनः आज्ञापयद्वन्द्वं तस्य रावणक्रोधमुच्चितः। वदे तस्य समाज्ञप्ते रावणेन दुरात्मना निवेदितवतो दौत्यं नानुमेने विभीषणः। तं रक्षोधिपतं क्रुद्धं तच्च कार्यमुपस्थितं विदित्वा चिन्तयामास कार्यं कार्यविधौ स्थितः। निश्चितार्थस्ततः साम्ना पूज्यं शत्रुजिदग्रजम् उवाच हितमत्यर्थं वाक्यं वाक्यविशारदः। क्षमस्व रोषं त्यज राक्षसेन्द्र प्रसीद मद्वाक्यमिदं शृणुष्व। वदं न कुर्वन्ति परावरज्ञा धूतस्य सन्तो वसुधादिपेन्द्राः। राजधर्मविरुद्धं च लोकवृत्ते च गर्हितं तव चासदुस्रं वीरकपेरस्य प्रमापणम्। धर्मज्ञच्च कृतघ्नच्च राजधर्मविशारदः परवरज्ञो भूतानां त्वमेव परमाद्धवित्। गृह्यन्ते यदि रोषेण तद्वादृशोऽपि विपच्चितः ततः शास्त्रविपच्चित्वं श्रम एव हि केवलम्। तस्मात् प्रसीद शत्रुघ्न राक्षसेन्द्र दुरासदा युक्तायुक्तं विनिश्चित्य दूतदण्डो विधीयताम्। विभीषणवचः श्रुत्वा रावणो राक्षसेश्वरः रोषेण महिताविष्टो वाक्यमुत्तरमब्रवीत्। न पापानां वदे पापं विद्यते शत्रुसूदना तस्मादेनं वदिष्यामि वानरं पापचारिणम्। अधर्ममूलं बहुरोषयुक्तम् अनार्यजुष्टं वचनं निशम्य उवाच वाक्यं परमार्धतत्त्वं विभीषणो बुद्धिमतां वरिष्ठः। प्रसीद लङ्केश्वर राक्षसेन्द्र धर्मार्धयुक्तं वचनं शृणुष्व। दूतानवध्या समयेषु राजन् सर्वेषु सर्वत्र वदन्ति सन्तः। असंशयं शत्रुरयं प्रवृद्धः कृतं ह्यनेन प्रियमप्रमेयम्। न दूतवध्यां प्रवदन्ति सन्तो धूतस्य दृष्टा बहवो हि दण्डाः। वैरूप्यमङ्गेषु कशाभिघातो मौढ्यं तदा लक्ष्मणसन्निपाताः। एतान् हि दूते प्रवदन्ति दण्डान् वदस्तु धूतस्य न शत्रोऽपि। कथं च धर्माद विनीत बुद्धिः परावर प्रत्यय निश्चितार्थाः। भवद्विदः कोपवशे हि तिष्ठेत् कोपं नियच्छन्ति हि सत्त्ववन्तः। न धर्मवादे न च लोकवृत्ते न शास्त्रबुद्धिग्रहणेषु चापि विद्येत कच्चित्तव वीर्यतुल्यस्त्वं ह्युतमः सर्वसुरासुराणां। न चाप्यस कापेर्घाते कञ्चित् पश्याम्यहं गुणम्। तेष्वयं पात्यतां दण्डो यैरयं प्रेषितः कपिः। साधुर्वा यदि वा साधुः परैरेष समर्पितः। ब्रुवन् परार्धं परवान्न धूतो वदमर्हति। अपि चास्मिन् हते राजन्नान्यं पश्यामि केचरम्। इह यः पुनरागच्छेत् परं पारं महोदधेः। तस्मान्नास्य वदे यत्नः कार्यः परपुरञ्जय। भवान् सन्धेषु देशेषु यत्नमास्तातुमर्हति। अस्मिन् विनष्टे न हि दूतमन्यं पश्यामि यस्तौ नरराजपुत्रौ युद्धाय युद्धप्रिय दुर्विनीतौ उद्योजये दीर्घपदावरुद्धौ। पराक्रमोत्साहमनस्विनां च सुरासुराणामपि दुर्जयेन त्वया मनोननन्दनैरृतानां
युद्धाय तीर्णासयुतं न युक्ता हिताच्च सूराच्च समिता हताच्च कुलेषु जाताच्च महागणेषु मनस्विनश्चस्त्रभूतां वरिष्ठा कोट्यग्रतस्ते सुभृताच्च योधाः तदेकदेशेन बलस्य तावत् केचिद्वादेशकृतोऽभियान्तु तौ राजपुत्रौ विनिगृह्य मूढौ परेषु ते भावयुतं प्रभावम् निशाचराणामधिपोऽनुजस्य विभीषणोऽस्योत्तमवाक्यमिष्टम् जग्राह बुद्ध्यासुरलोकशत्रुर्महाबलो राक्षसराजमुख्यः इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 52 सर्गः। अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 53 सर्गः। तस्य तद्वचनं श्रुत्वा दशग्रीवो महाबलः देशकालहितं वाक्यं भ्रातुरुत्तरमब्रवीत् सम्यगुक्तं हि भवता दूतवद्या विगर्हिता अवश्यं तु वदाधन्यः क्रियतामस्य निग्रहः कपीनां किल लाङ्गूलम् इष्टं भवति भूषणम् तदस्य दीप्यतां शीघ्रं तेन दग्धेन गच्छतु ततः पश्यन्त्विमं दीनम् अङ्गवैरूप्यकर्षितम् समित्रज्ञातयः सर्वे बान्धवाः सुसुहृज्जनाः आज्ञापयद्राक्षसेन्द्रपुरं सर्वं सचत्वरम् लाङ्गूलेन प्रदीप्तेन रक्षोभिः परिणीयताम् तस्य तद्वचनं श्रुत्वा राक्षसाः कोपकर्षिताः वेष्टयन्ति स्म लाङ्गूलम् जीर्णैः कार्पसकैः पटैः संवेष्ट्यमाने लाङ्गूले व्यवर्तत महाकपिः शुष्कमिन्दनमासाद्य वनेष्विव हुताशनः तैलेन परिष्यात्यातातेऽग्निं तत्राभ्यपातयन् लाङ्गूलेन प्रदीप्तेन राक्षसांस्तानपातयत् रोषामर्षपरीतात्मा बालसूर्यसमाननः लाङ्गूलं सम्प्रदीप्तं तु दृष्टं तस्य हनूमतः सहस्त्रीबालवृद्धाश्च जग्मुः प्रीता निशाचरा स भूयः सङ्गतैः क्रूरैर्राक्षसैर्हरिसत्तमः निबद्धकृतवान् वीरस्तत्कालसदृशीं मतिम् कामं खलु न मे शक्ता निबद्धस्यापि राक्षसाः चित्वा पाशान् समुत्पत्य हन्यामहमिमान् पुनः यदि भर्तृहितार्थाय चरन्तं भर्तृशासनात् बध्नन्त्येते दुरात्मनो न तु मे निष्कृतिः कृता सर्वेषामेव पर्याप्तो राक्षसानामहं युधि किं तु रामस्य प्रीत्यर्थं विषहिष्ये हमीदृशम् लङ्काचारयितव्या वै पुनरेव भवेदिति रात्रौ न हि सदृष्टा मे दुर्गकर्मविधानतः अवश्यमेव द्रष्टव्या मया लङ्का निसाक्षये कामं बद्धस्य मे भूयः पुच्छस्योद्दीपनेन च पीडां कुर्वन्तु रक्षांसि न मे स्त्रीमनसश्रमः ततस्ते संभृताकारं सत्त्ववन्तं महाकपिं परिगृह्य ययुर्हृष्टा राक्षसा कपिकुञ्जरं शङ्खभेरीनिनादैस्तं घोषयन्त्वस्वकर्मभिः राक्षसा क्रूरकर्मणा चारयन्ति स्म तां पुरीम् अन्वीयमानो रक्षोभिर्ययौ सुखमरिन्दमः हनुमान् चारयामास राक्षसानां महापुरीं हतापश्च द्विमानानि विचित्राणि महाकपिः
संवृतान् भूमिभागान् च सुविभक्तान् च चत्वरान् विदिच्य गृहसम्बन्धा कपिः शृङ्गाटकानि च तदा रच्योपरच्याश्च तदैव गृहकान्तरान् गृहान् च मेघसङ्काशान् ददर्श पवनात्मजः चत्वरेषु चतुष्केषु राजमार्गे तथैव च घोषयन्ति कपिं सर्वे चारीक इति राक्षसाः स्त्रीबालवृद्धा निर्जग्मुस्तत्र तत्र कुतूहलात् तं प्रदीपतलाङ्गूलं हनुमन्तं दिदृक्षवः दीप्यमाने ततस्तस्य लाङ्गूलाग्रे हनुमतः राक्षस्यस्ता विरूपाक्षः संसुद्धे व्यासत्तप्रियम् यस्त्वया कृतः संवादः सीते ताम्रमुखः कपिः लाङ्गूलेन प्रदीप्तेन स एष परिणीयते श्रुत्वा तद्वचनं क्रूरम् आत्मापहरणोपमम् वैदेही शोकसन्तप्ता हुतासनमुपागमत् मङ्गलाभिमुखी तस्या सातादासीन्महाकपेः उपतस्ते विशालाक्षी प्रयता हव्यवाहनम् यद्यस्ति प्रतिशुश्रूषा यद्यस्ति चरितं तपः यदि चास्त्येकपत्नीत्वं सीतो भव हनूमतः यदि किञ्चदनुक्रोशस्तस्य मय्यस्ति धीमतः यदि वा भाग्यशेषो मे सीतो भव हनूमतः यदि मां वृत्तसम्पन्नां तत्समागामलालसं स विजानाति धर्मात्मा सीतो भव हनूमतः यदि मां तारयेदार्याः सुग्रीवः सच्चसङ्गरः अस्मादुःखाम्बुसंरोधात् सीतो भव हनूमतः ततस्तीक्ष्णार्चिरव्यग्रप्रदक्षिणशिखो नलः जज्ज्वलामृगसाभाक्षः संसन्निव शिवं कपेः हनूमज्जनकच्चापि पुच्चानलयुतो निलः ववौ स्वास्थ्यकरो देव्या प्रालेयानिलशीतलः दह्यमाने च लाङ्गूले चिन्तयामास वानरः प्रदीप्तोऽग्निरयं कस्मात् न मां दहति सर्वतः दृश्यते च महाज्वालः करोति न च मे रुजम् शिशिरस्येव समात्पातो लाङ्गूलाग्रे प्रतिष्ठितः अथवा तदिदं व्यक्तं यद्दृष्टं प्लवता मया रामप्रभावादाश्चर्यं पर्वतः सरितां पतौ यदि तावत् समुद्रस्य मैनाकस्य च धीमतः रामार्धं सम्भ्रमस्तादृक् किमग्निर्न करिष्यति सीतायाश्च नृशंसेन तेजसा राघवस्य चापि तुच्च मम सख्येन न मां दहति पावकः भयस्य चिन्तयामास मुहूर्तं कपिकुञ्जरः उत्पपातादवेगेन ननाद च महाकपिः पुरद्वारं ततः श्रीमान् शैलशृङ्गमिवोन्नतम् विभक्तरक्षःसम्भादम् आससाधानैलात्मजः स भूत्वा शैलसङ्काशः क्षणेन पुनरात्मवान् ह्रस्वतां परमां प्राप्तर्बन्धनान्यवसातयत् विमुक्तश्चाभवत् श्रीमान् पुनः पर्वतसन्निवः वीक्षमाणश्च ददृशे परिगं तोरणाश्रितं सतं गृह्य महाबाहु कालयास परिष्कृतं रक्षिणस्तान् पुनः सर्वान् सूदयामास मारुतिः सतान् हत्वा रणचण्डविक्रमः समीक्षमाणः पुनरेव लङ्कां प्रदीप्तलाङ्गूलकृतार्चिमाली प्रकाशातादित्य इवार्चिमाली इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 53 सर्गः। अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 54 सर्गः।
वीक्षमाणस्ततो लङ्काम् कपिकृतमनोरथः वर्धमानसमुत्साह कार्यशेषमचिन्तयत् किं नु कल्ववसिष्ठं मे कर्तव्यमिह साम्प्रतम् यदेषां रक्षसां भूयाः सन्तापजननं भवेत् वनं तावत् प्रमिदतं प्रकृष्टा रक्षसा हताः बलैकदेशः क्षपितः शेषं दुर्गविनाशनम् दुर्गे विनाशिते कर्म भवेत् सुखपरिश्रमम् अल्पयत्नेन कार्येऽस्मिन् मम स्यात् सफलः श्रमः यो ह्ययं मम लाङ्गूले दीप्यते हव्यवाहनः अस्य सन्तर्पणं न्यायं कर्तुमेभिर्गृहोत्तमैः ततः प्रदीप्तलाङ्गूलः सविद्युदिवतो यदः भवनाग्रेषु लङ्कायार्विचचार महाकपिः गृहाद् गृहं राक्षसानाम् उद्यानानि च वानरः वीक्षमाणो ह्यसन्त्रस्तप्रसादाञ्च चचारसः अवप्लुत्य महावेग प्रहस्तस्य निवेशनम् अग्निं तत्रस्य निक्षिप्य स्वसनेन समो बली ततोऽन्यत् पप्लुवे वेश्म महापार्श्वस्य वीर्यवान् मुमोच हनूमानाग्निं कालानलशिखोपमम् वज्रदंष्ट्रस्य च तथा पुप्लवे स महाकपिः सुखस्य च महातेजः सारणस्य च धीमतः तदा चेन्द्रजितो वेश्म ददाहारियूथपः जम्बूमाले सुमाले च ददाह भवनं ततः रश्मिकेतोश्च भवनं सूर्यशत्रोस्तथैव च ह्रस्वकर्णस्य दंष्ट्रस्य रोमसस्य च रक्षसः युद्धोन्मत्तस्य मत्तस्य ध्वजग्रीवस्य रक्षसः विद्युज्जिह्वस्य घोरस्य तदा हस्तिमुखस्य च करालस्य पिशाचस्य शोणिताक्षस्य चैव हि कुम्भकर्णस्य भवनं मकराक्षसस्य चैव हि यज्ञशत्रोश्च भवनं ब्रह्मशत्रोस्तदैव च नरान्तकस्य कुम्भस्य निकुम्भस्य दुरात्मनः वर्जयित्वा महातेजा विभीषणगृहं प्रति क्रममाणक्रमेणैव ददाह हरिपुङ्गवः तेषु तेषु महर्षेषु भवनेषु महायसाः गृहेषु वृद्धिमतां वृद्धिं ददाह स महाकपिः सर्वेषां समतिक्रम्य राक्षसेन्द्रस्य वीर्यवान् आससाघातलक्ष्मीवान् रावणस्य निवेशनम् ततस्तस्मिन् गृहे मुख्ये नानारत्नविभूषिते मेरुमन्दरसङ्कासे सर्वमङ्गलशोभिते प्रदीप्तमग्निमुत्सृज्य लाङ्गूलाग्रे प्रतिष्ठितम् ननाद हनूमान् वीरो युगान्तजलदो यथा स्वसनेन च संयोगात् अतिवेगो महाबलः कालाग्निरिव जज्ज्वला प्रावर्धत हुताशनः प्रदीप्तमग्निं पवनस्तेषु वेश्म स्वचारयत् अभूच्छ्वसन संयोगात् अतिवेगो हुताशनः तानि काञ्चन जालानि मुक्ता मणिमयानि च भवनान्यवसीर्यन्त रत्नवन्ति महान्ति च तानि भग्नविमानानि निपेतुर्वसुधातले भवनानीव सिद्धानाम् अम्बरात् पुण्यसंशये
సంజగ్నే తుమూలः శబ్దో రాక్షసానాం ప్రధావతాం స్వగృహస్య పరిత్రాణే భగ్నోత్సాహగతः శ్రియాం నూనమేషోऽగ్నిరాయతः కపిరూపేణ హాయితి నందంతః సహసాపేతుస్తనందయదరస్త్రియాः కాచిదగ్నిపరిత్యేభ్యో అర్మేభ్యో ముక్తమూర్ధజాः పతంత్యో రేజిరేభ్యేభ్యः సౌదామిన్య ఇవాంబరాత్ వజ్రవిద్రుమవైడూర్య ముక్తా రజత సంహితాన్ విచిత్రాన్ భవనాన్ ధూతాన్ స్యంద్యమానాన్ దదర్శ సః నాగ్నిస్తృప్యతి కాష్టానాం తృణానాం హరియూతపః నాగ్నిర్నాపి విషస్తానాం రాక్షసానాం వసుంధరా క్వచిత్ కింశుక సంకాశా క్వచిత్ చాల్మలి సన్నిభాః క్వచిత్ కింకుమ సంకాశాసికా వహ్నే చకాసిరే హనుమతా వేగవతా వానరేణ మహాత్మనా లంకాపురం ప్రదగ్ధం తత్ రుద్రేణ త్రిపురం యథా తతస్తు లంకాపుర పర్వతాగ్రే సముత్థితో భీమ పరాక్రమోऽగ్నిః ప్రసార్య చూడావలయం ప్రదీప్తో హనుమతా వేగవతా విసృష్టః యుగాంతకాలానలతుల్య వేగः సమారుతోऽగ్నిర్వివృదే దివస్పృక్ విధూమరశ్మిర్భవనేషు శక్తో రక్షः శరీరాజ్య సమర్పితార్చిః ఆదిత్యకోటి సదృశः సుతేజా లంకాం సమాప్తాం పరివార్య తిష్టన్ శబ్దైరనేకైరశని ప్రరూఢై విందన్నివాండం ప్రభవో మహాగ్నిః తత్రాంబరాదగ్నిరది ప్రవృద్ధో రుక్ష ప్రభ కింశుక పుష్పచూడః నిర్వాణ ధూమాకుల రాజయచ్చా నీలోత్పలాభా ప్రచకాశిరేభ్రాః వజ్రిమాహేంద్రస్థిదశేశ్వరో వా సాక్ష్యాద్యమో వా వరుణో నిలో వా రుద్రోగ్నిరర్గోధనధచ్చ సోమో న వానరోऽయం స్వయమేవ కాలః కిం బ్రహ్మణः సర్వపితామహస్య సర్వస్య దాతుశ్చతురాననస్య ఇహ గతో వానరూపధారీ రక్షోపసంహారకర ప్రకోపః కిం వైష్ణవం వా కపిరూపమేత్య రక్షో వినాశాయ పరం సుతేజః అనంతమవ్యక్తమచింత్యమేకం స్వమాయయా సంప్రతమాగతం వా ఇత్యేవమూర్చిర్బహవో విశిష్టా రక్షో గణస్తత్ర సమేత్య సర్వే సప్రాణి సంగాంస గృహాంస వృక్షాం దగ్ధాం పురీం తా సహసా సమీక్ష్య తతస్తు లంకా సహసా ప్రదగ్ధా స రాక్షసా సస్వరథా సనాగా సపక్షి సంగా సమృగ్గా సవృక్షా రురోదధీనా తుములం సశబ్దం హా తాత హా పుత్రక కాంతమిత్ర హా జీవితం భోగయుతం సుపుణ్యం రక్షోభిరేవం బహుదా భృబుద్భిః శబ్దకృతో ఘోరతరస్సు భీమః హుతాశనజ్వాల సమావృత్తా సా హత ప్రవీరా పరివృత్త యోధా హనుమత క్రోధ బలా విభూత బభూవా శాపోపహతేవ లంకా ససంభ్రమత్రస్త విషణ్ణ రాక్షసం సముజ్వల జ్వాల హుతాశనాంకితం దదర్శ లంకాం హనుమాన్ మహామానః స్వయంభూ కోపపాహతామివావినం భంక్త్వా వనం పాదపరత్న శంకులం హత్వా తు రక్షాంసి మహంతి సంయుగే దగ్ధ్వా పురీం తాం గృహరత్నమాలినిం
तस्थौ हनुमान् पवनात्मजः कपिः त्रिकूटशृङ्गाग्रतले विचित्रे प्रतिष्ठितो वानरराजसिंहाः दीप्तलाङ्गूलकृतार्चिमाली व्यराजादित्य इवांशुमाली स राक्षसांस्तान् सुबाहुञ्च हत्वा वनं च भक्त्वां बहुपादपं तत् विसृज्य रक्षो भवनेषु चाग्निम् जगाम रामं मनसा महात्मा ततो महात्मा हनुमान् मनस्वी निशाचराणां क्षतकृत् कृतार्थः रामस्य नाथस्य जगत्त्रायाणां श्रीपादमूलं मनसा जगाम ततस्तु तं वानरवीरमुख्यं महाबलं मारुततुल्यवेगं महामतिं वायुसुतं वरिष्ठं प्रतुष्टवद्देव गणाच्च सर्वे हन्त्वा वनं महातेजो हत्वा रक्षांसि संयुगे दग्ध्वा लङ्कापुरीं रम्यां राजसमः तत्र देवास गन्धर्वा सिद्धाश्च परमर्षयः दृष्ट्वा लङ्का प्रदग्धां तां विस्मयं परमं गताः तं दृष्ट्वा वानरश्रेष्ठं हनुमन्तं महाकपिं कालाग्निरिति सञ्चिन्त्य सर्वभूतानि तत्र सुः देवाच्च सर्वे मुनिपुङ्गवाच्च गन्धर्व विद्याधर नागयक्षाः भूतानि सर्वाणि महान्ति तत्र जग्मुः परां प्रीतिमत्तुल्यरूपाम् इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 45 सर्गः।